दशकं 24 4 5 6 श्लोकास् ततोऽस्य प्रह्लादः समजनि सुतो गर्भवसतौ मुनिर्वीणा पाणेः अधिगत भवद्भक्ति महिमा स वै जात्या दैत्य शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम् ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापानेः अधिगत भवद्भक्तिमहिमा स वै जात्या दैत्या शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदारहरताम् सुरारीणां हास्यं तव चरणदास्यं निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरसिसिक्षच्छि रममुम् गुरुप्रोक्तं चासा विदमिदमभद्राय दृढमिति वपाकुर्वन् सर्वं तव चरणभक्त्यैव केगे तावत्तु यावत्तु ऐकार भक्त्वैव ववृधे सुरारीणां हास्यं तव चरणदास्यं निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरसिसिक्षच्छिरममुम् गुरुप्रोक्तं चासा विदमिदमभद्राय दृढमिति वपाकुर्वन् सर्वं तव चरणभक्त्वैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्ठेथ तनये भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमति रस्येत्य भिविदन् वधोपायानस्मिन् व्यतनुत भवत्पाद शरणे अधीतेषु श्रेष्ठं किमिति परिपृष्ठेथ तनये भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापानेः अधिगत भवद्भक्तिमहिमा स वै जात्या दैत्य शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यं तव चरणदास्यं निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरसिसिक्षच्छिरममुम् गुरुप्रोक्तं चासा विदमिदमभद्राय दृढमिति वपाकुर्वन् सर्वं तव चरणभक्त्वैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्ठेथ तनये भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा
सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे।